ईशानां जगतोऽश वेङ्कटपतेर्विष्णों परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्ति संवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् श्रीमन्कृपाजलनिधे सर्वलोक सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशीलशुलभाश्रितपारिजाता श्रीवेङ्कटेश चरणौ शरणं प्रपद्ये आनूपुरार्चितसुजातसुगन्धिपुष्पसौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सद्यो विकासि समुदित्वरसान्द्ररागसौरभ्यनिर्भरसरोरुहसाम्यवार्तां सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये रेखामयध्वजसुधाकलशातपत्रवज्राङ्कुशाम्बुरुहकल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये ताम्रोधरद्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूत महेन्द्रनीलौ उद्यन्नकांसुबिरुदस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपतिक्लममाददानौ कान्तानवास्मानसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये।